गणेशपुराणम् उपासनाखण्ड 270तमोऽध्यायः। कृतवीर्याणाङ्गहीनस्य पुत्रस्य प्राप्तिः। शूरसेन उवाच व्रते जाते कथमभूत् तयोः पुत्रशतक्रतो तत्सर्वं मे वद विभो विस्तरात् परिपृच्छतः। इन्द्र उवाच किं किं न जायते राजन् परितुष्टे गजानने प्रसादात् तस्य सा राज्ञी गर्भदग्ध्रे नृपस्य यत् प्रसूता नवमे मासी मङ्गलं पुत्रमैक्षत द्विस्कन्धं चारुवदनं बाहुहस्तविवर्जितम् सुनासं पद्मनयनम् ऊरोजानुविवर्जितं जङ्घापादविहीनं तं दृष्ट्वा मातारुदोदः। सोवाच दुर्भगाया कथमभूत् ईदृशो बालको मम करपादविहीनोऽयं कथं दत्तो गजानन आसंशुभाहं वन्द्यैव किमीदृक्पुत्रवत्यहं कथं न जातो नाशो मे पूर्वजन्म कृतेन सह कथं प्रसादफलितस्तवापि द्विरदानन कथं ब्राह्मणवाक्यानि निष्फलानि दृशानि मे पाणिभ्यां निघ्नति वक्षो ललाटं च मुहुर्मुहुः तस्यां रुदत्यां सर्वांस्तां रुरुदुस्तत्र यास्थिताः तासां कोलाहलं श्रुत्वा नृपोऽपि तत्र चागमत् तस्यापि रुदितं श्रुत्वा प्रधाना अपि चागमन् तेषां च रुदितं श्रुत्वा नागरा रुरुदुस्तदा। राजोवाच केयं दीनानुकम्पित्वं तव देव गजानन कथं दया कृता तेऽद्य मह्यमेवं प्रदर्शिता कथं स्मरणमात्रेण पापाणि हरसे नघ जपस्तपस्मृतिर्दान पूजनं द्विजतर्पणम् अनुष्ठानं तथा होमः सर्वं व्यर्थं गतं मम तस्माद्यैवं हि बलवत् प्रयत्नस्तु निरर्थकः न ज्ञायते कर्मगतिः कदा किं वा भविष्यति मूषक प्राप्यते यद्वत् पर्वतस्य विदारणात् तथा मे जानि पुत्रेयम् आजन्म कृतयत्नतः। तत ऊचो प्रकृतयो नृपं शोकाकुलं तदा प्रधाना ऊचुः अलं शोकेन भूपाल कथं भाव्यन्यथा भवेत् रामः किं न मृगं वेद तत्पृष्टं गत एव सः धर्मराजो न किं वेद निषिध्यं द्यूतकर्म तत् तथापि स गतोरन्तुं सर्वं हित्वा वनं गतः चारुता न भवेदस्य भ्रशमाक्रन्दीते सति
अदृष्टं चेत् भवेत् सम्यक् अग्रे चारोरयं भवेत् पुष्पं फलं वा कालेन यथा याति महीरुहा तथा कालेन भविता सम्यक् च पृथिवीपतिः इन्द्रवाच इत्यमात्य वच श्रुत्वा सावधानो भवन् नृपः उवाच नृपपत्नीं ताम् उत्तिष्ठोत्तिष्ठमाशुचः स्वयं च सुमना राजा समाहूय द्विजोत्तमान् गणेशपूजनं चक्रे स्वस्ति वाचनमेव च कृत्याभ्युदयिकश्राद्धं ददो दानान्यने माल्यालङ्कारवासांसि गावो रत्नान्यनेकशः सुहृत्सम्बन्धी भृत्येभ्यो वस्त्राणि विविधानि सह नानावादित्रजीवेभ्यो ददौ राजा यथार्हतः बन्दिचारणदीनान्ध कृपणेभ्यश्च सर्वशः गृहे गृहे च ताम्बूल शर्करा दापयच्च सः कार्तवीर्येति नामास्य चकारैकादशेहने भोजयामास नगरं महोत्साहपुरस्सरम् ततो 12 वर्षाणि व्यतीतानि सुतस्य आययो स्वेच्छया तस्य दत्तात्रेयस्तदा गृहम् पादयो स्वशिरस्थाप्य कृतवीर्यो ननामतम् आलिलिङ्ग मुनिस्तं स उत्थाय नृपसत्तमम् उपविश्यासने रम्ये पूजयामास सादरम् विष्टरं पाद्यमर्घ्यं च गां च वस्त्रोपवीतकम् ददौ धूपं च दीपं च नैवेद्यं विविधं फलम् उद्वर्तनं च ताम्बूलं रत्नकाञ्चन दक्षिणाम् सुप्रसन्नं सुखासीनं पादसंवाहनादिभिः उवाच राजा सम्यक्तं दत्तात्रेयं महामुनिम् जन्म जन्मान्तरीयं मे पुण्यं फलितमद्य वै यच्चर्म चक्षुषां जातं साक्षात् ते दर्शनं मुने अग्रे शुभतरं भावी प्रसादात् तव सुव्रत यतो भवादृशां नैव दर्शनं पापकर्मणाम् कृतवीर्यवच श्रुत्वा दत्तात्रेयस्तमब्रवीत् अपूर्वं तनयं तेद्य द्रष्टुकामोऽहमागतः तत आनन्दयुक्तोऽसौ नृपप्राह मुनिं पुनः नृपवाच अनुष्ठानं तपोदानं वृथा मम गतं व्रतम् जगदीशेन दत्तोऽयं पुत्रो हृच्छल्य एव सः अनेन दर्शनीयेन गतश्चादर्शनीयताम् इन्द्रोवाच आनीय बालकं तस्मै मुनये दर्शयन् नृपः आच्छादयन्नेत्रकञ्जे तत्सुतं वीक्ष्य सन्मुनिः ज्ञात्वा ध्यानेन तत्कर्मं मुनिस्तं पुनरब्रवीत् अयमेव सुतो राजन् कर्ता सर्वान् विजित्यः नाचान्तोऽसि विजृम्भ्य
त्वं संकष्टिव्रतजागरे निन्दितो व्रतराजस्तु सर्वसंकष्टनाशनः अंगहीन सुतो जात उपायात् सांगतामियात् राजोवाच ऋतमुक्तं त्वया स्वामिन् कृपां कृत्वा वदस्व मे येनोपायेन सांगो मे त्वत्प्रसादात् सुतो भवेत् इन्द्रोवाच मुनिस कृपयाविष्टस्तत्सुताये तदाब्रवीत् मन्त्रमेकाक्षरं सांगं तत ऊचे पुनश्च तम् आराधनं गणेशस्य मन्त्रेणानेन भक्तितः उपवासैकभक्तानां नियमान् कुरु सुव्रत 12 ततस्तुभ्यं दर्शनं स च दास्यति तद्दृष्टिपातमात्रेण दिव्यदेहो भविष्यसि इत्युक्त्वा नृपमामन्त्र्य पिदधे मुनिपुङ्गवः गते मुनौ ततः पुत्रः पादैनो महामनः जगादकृतवीर्यं स गहनं प्रापयस्य माम् गजानन प्रसादार्थम् अनुष्ठानं करोम्यहम् रुदित्वपितरौ तस्य श्रुत्वा वाणीं तदीरिताम् अप्रेषयद्वनं चारु नरयानेन तं पिता भृत्यापर्णकुटीमध्ये संस्थाप्य नगरं ययुः तस्थौ तत्र स्वयं सम्यक् तपसे कृतनिश्चयः तस्थौ तत्र स्वयं सम्यक् तपसे कृतनिश्चयः इति श्रीगणेशपुराण उपासनाखण्डे 270तमोऽध्यायः।